अथ श्री चिदंबर भक्तानंद स्तोत्रम् ओम वंदेहं परमानंद मंदिरं सुंदराननं सांबं जटांबरालं विशंबरं श्री चिदंबरं अस्तिभाति प्रियंचेति वस्तु प्रस्तूयते बुधैः तदस्तु स्वस्ति विस्तारान्नस्तु चैदंबरं महः आविरस्तु महात्मा मे पुरतः श्री चिदंबरः मंदहासमुखां भोजः सान्वयन्नीति पूर्वकम् ध्यायन्ति यस्य वरसुन्दर दिव्यरूपम् देवादजो हृदि सदा वरदस्य शंभोः तं भक्तपोषमति सान्द्रदजाकटाक्षम् ध्यायाम्यहं सकलकष्टविमुक्तिहेतुम् नमोस्तु मल्लारिसुधीन्द्रपुत्र नमोस्तु विख्यातमहाचरित्र नमोस्तु भक्तस्तुतिपात्रगात्र नमो नमस्तेस्तु मुरारिमित्र नित्यं नौमि सरस्वती प्रियतमं निर्वाणसौख्यप्रदम् नित्यानित्य विवेकतत्त्वविदितं नित्योत्सव श्रीकरम् अत्याश्चर्यकथं विनोदसदनं वेदान्तविनिष्ठितं भक्तिश्रीसुखलब्धजे सुकविता चातुर्यसंसिद्धजे वीक्षे कदा कमलचारु विशालनेत्रं प्रेमास्पदं मधुरभाषणवार्यहृद्यं सौन्दर्यरूपमरुणाधरमञ्चिताङ्गम् देवी समेतममृतांशुनिभाननन्दम् तत्सुन्दरास्यन्तदुदाररूपम् तन्मन्दहास्यन्तदनल्पतेजः तन्मार्दवञ्चोक्तिषु तच्चरित्रम् किं वर्णयामि श्रुतिवागगम्यम् यं दृष्ट्वा परितुष्टिमेति न जनोऽध्यायन्ति यं सूरजः गायन्तीह सुगाजकाजमनिशं मुह्यन्ति यञ्चाङ्गनाः तन्देवं जनलोचनोत्सवकरं विद्वत्सभामध्यगम् देवीभ्यामनुसेवितं हृदि भजे सर्वार्थदं सादरम् व्रजचरणमनन्तं विश्वतः कीर्तिमन्तं कलिकलुषविनाशं कान्तिसारावकाशम् श्रितजनसुरभूजं शिष्टहृत्पद्मपूजं जगदवनविचारं सर्ववेदान्तसारम् यद्दर्शनं सकलकष्टविमुक्तिबीजं यद्वन्दनं सकलभाग्यविवृद्धिबीजं यत्पूजनं सकलमोक्षसुखैकहेतुः तस्मै नमो भगवते शिवते सतेस्तु बभूव भूमौ परमेश्वरोऽसौ चिदम्बराख्यः स शिवोऽवतीर्णः यस्य प्रभावो निगमैरगम्यः यन्मायया मुह्यत एव लोकः यस्य प्रसादे सति भक्तिभाजाम् भुक्तिश्च मुक्तिश्च भवत्यजत्नात् यस्यावतारे भवदार्यसौख्यम् तमेव देवं शरणं व्रजामि वितरमनिकटाक्षं विश्वदानैकदक्षं कलुषभजविपक्षं कामिनां कल्पवृक्षं कुमतिनिचयशिक्षं कुम्भिनी देवपक्षं सकलभरणदीक्षं सर्वदा साधुरक्षं आनीय नीरमवनी सुरवर्यजालसन्तर्पणे घृतमकारिरगेणजेन यस्य प्रभावमभिबुध्यमनीषिणोऽपि संशेरते नर इति श्रयतं सुखाय।